स्वामिनः राजदण्डे ఎవరికైనా బాక్స్లో అయినా ఓం వామదేవ మహర్షయే నమః पूजयामि ओम जाबाले महर्षये नमः पूजयामि जाबाले महर्षये नमः जाबाले महर्षये ओम कश्यप महर्षये नमः कश्यप महर्षि मावाहयामि स्थापयामि पूजयामि गौतम महर्षये नमः गौतम महर्षि मावाहयामि स्थापयामि पूजयामि कात्यायन महर्षये नमः कात्यायन महर्षि स्थापयामि पूजयामि सुयज्ञ महर्षये नमः सुयज्ञ महर्षि मावाहयामि स्थापयामि पूजयामि विजयाय नमः विजय मावाहयामि स्थापयामि पूजयामि वसिष्ठ वामदेव जाबालि काश्यप कात्यायन सुयज्ञ विजयो गौतमस्तथा अष्टम महर्षिमवं आवाहयामि स्थापयामि पूजयामि आवाहदेभ्यः सर्वेभ्यो देवेभ्यो नमः ध्यायामि सर्वेभ्यो देवी देवताभ्यो नमो नमः पुरुषसूक्तविधानेन पूजां च करिष्ये सहस्रशीर्षा पुरुषः सहस्राण्यः पुनरस्मात् दिक्षो पुनः प्राणमेहनोधेयम् दोक्पश्ये मधुरमुच्चरन्दमनुदे मृयानस्वस्तेऽमृतं वै प्राणामृतमाप प्राणानेव स्थानमपः स्वामीन्द्र जगन्नाथ यावत् पूजावसानकं तावत् तन्त्रिभावेन कलशेऽस्मिन् सन्निधे अस्मिन् पीठे सर्वेषां सर्वे देवता परिवार मण्डपस्थितावाहिदेभ्यो देवेभ्यो नमः प्राणप्रतिष्ठा मुहूर्तस्तुभमुहूर्तोऽस्तु गुरु विश्वान्यङ्गानि तनूः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानलेभ्यः नमोऽस्तु चन्द्रार्कमनोद्गणेभ्यः महामण्डपे मध्ये पुष्पकमासने मणिमये वेलासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुभे दत्तं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजेष्यामि भूमिसुता पुरुस्तु हमां पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदवयोर्वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् कोमलरतिं रामं भजेष्यामलरामाय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते सीतारामचन्द्रब्रह्मणे नमः दक्षिणे लक्ष्मणोऽयस्य वामे जनकात्मज पुरतो मारुतर्यस्य तं वन्दे रघुनन्दनं श्रीरामचन्द्रपरब्रह्मणे नमो नमः ध्यायामि सहस्रदीर्घजागृतः रक्षसास्त्रपादुर्भोमं विशुद्धवृत्ताद्यचतुराङ्गुलम् आवाहयामि पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं मुदामदत्तस्यैषानः हिरण्येनादिरोहति नवरत्नदेव सिंहासनाद्धे पुष्पं समर्पयामि सिंहासनं समर्पयामि एतावानस्य महिमा अतोज्जायागुष्ठमूर्धः पादोस्विश्वाभूतानि त्रिपादस्यामृतनन्दिनी श्रीरामचन्द्र परब्रह्मणे नमो नमः सांगसपररामचन्द्र परब्रह्मणे राज्यं समर्पयामि पुरुषः पादोस्यः भवात्मनः यदो विश्वं व्यक्रामदो साजनानजने सांगसपरिवार श्रीरामचन्द्र परब्रह्मणे नमो नमः अस्तयोः अर्घ्यं समर्पयामि तस्मात् विराजो अधिपुरुषः जातो अत्यरिच्यता पश्चात् भूमिमथोपरः सांगसपरिवार श्रीरामचन्द्र परब्रह्मणे नमो नमः मुखे शुद्ध आचमनीयं समर्पयामि अधिवर्गं समर्पयामि ॐ तस्मात् पुरुषेण हविषा देवायज्ञवदन्वता वसन्तो अस्यासीराज्यं ग्रीष्म यज्ञ शरद्भिः सप्तास्यामि नमोर्जेतधानामहे जो विश्वतमूलतः तस्य बाधयते हनः औषधेतमातरः स्नानं समन्वयामि स्नानानन्तरं शुद्धोदकस्नानानन्तरं शुद्धाचमनीयं समर्पयामि तञ्यज्ञं बर्हिः प्रौक्षन्न पुरुषं जातमक्रतः तेन देवा अयजन्दासाध्यारदगश्च सांगसपरिवार श्रीरामचन्द्र परब्रह्मणे नमो नमः वस्त्रं समर्पयामि तस्मात् यज्ञात् सर्वहुतः समृद्धं प्रजदाज्ञं विशोगुस्ताश्चक्रे वायव्यानो सांगसपरिवार श्रीरामचन्द्र परब्रह्मणे नमो नमः उपवीतं समर्पयामि शुद्धाचमनीयं समर्पयामि तस्मात् यज्ञात् सर्वहुतः अजस्सामार्यज्ञरे छन्दागुंसयज्ञरे तस्मात् यजस्तस्मात् जायता परिवार श्रीरामचन्द्र परब्रह्मणे नमो नमः दिव्यश्रीविरमलगन्धं परिकल्पयामि
अस्माकं तस्मादश्वाजायन्ता एकेचो भजाततः गावो हदिरे तस्मात् जाता जावयः सांगसपरिवार में श्री सीतारामचंद्र ब्रह्मणे नमः రామచంద్రమూర్తి చరిత్రను స్మరణ చేసి కార్యములన్నీ నడిపించుకునేవారుట. ఆ రాజ్యము యొక్క మహాత్మ్యం అటువంటిది. నిరంతరం ధర్మం ప్రతి చోట ప్రవర్తింపజేస్తూ రాజ్య పరిపాలన చేసిన వాడు రామచంద్రమూర్తి వారు. రామో విగ్రహ రామ భక్తి కలిగితే ప్రతి ఒక్కరికి కూడా విశిష్టమైనటువంటి ధర్మాచరణ స్థితి కలుగుతుంది. అందుకనే ఆనాడు ద్వాపర యుగం నుండి కూడా ఈనాటి వరకు ప్రతి ఒక్కరూ శ్రీరామనవమి, రామ కళ్యాణం, అలాగే మరి 10 రోజుల దివ్యమైనటువంటి జరుపుకోవడం అనేటువంటిది अगम सत्यं परमं वर्धन कृष्णपिंगलं बोधरे तम्बे रूपाय विश्वरूपाय वीरमोहनः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः అలాగే అల్పాయుష్యంతో మరణాలు లేవు. కాబట్టి అందరూ దీర్ఘాయుష్మంతులు, ఆరోగ్యవంతులు, సౌఖ్యవంతులు అంతా కూడా రామచంద్రమూర్తి వారు ప్రవర్తింపజేసినటువంటి ధార్మికంగా తమ నడవడిని చక్కగా తీర్చిదిద్దుకొని ధర్మం తప్పకుండా ప్రవర్తిస్తూ సర్వ సౌఖ్యములను కూడా పొందారు, సమస్త శుభములను కూడా పొందారు. శ్రీమాత్రే శిరస్యంజలిమాదాయ కైకేయ్యానందవర్ధనః. रामचंद्र प्रभु की जय, राजा रामचंद्र प्रभु की जय, जय श्री राम, श्री राम। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेवाय विद्महे समेत श्री रामचंद्र